श्रीमद्रामायणे सुन्दरकाण्डे दशमः सर्गः। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमानो हनुमान् ददर्श शयनासनं। दान्तकाञ्चन चित्राङ्गैः वैदूर्यैः च वरासनैः महार्हास्तरणोपेदैः उपपन्नं महाधनैः। तस्य चैकतमे देशे सौढ्यमाला विभूषितं ददर्श पाण्डरं छत्रं ताराधिपतिसन्निभं जातरूपपरिक्षिप्तं चित्रभानुसमप्रभम् अशोकमालाविततं ददर्श परमासनं वालव्यजनहस्ताभिः बीज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितं परमास्तरणास्तीर्णम् आविगाजिनसंवृतं धामभिर्वरमाल्यानां समन्तात् उपशोभितं तस्मिन् जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदं स तडिद्गणं वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तम् इव मन्दरं क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहं पीत्वापि परतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपं निःश्वसन्तं यथा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासर्पत्सभीतवत् अतारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीभं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपदशयनोत्तमं गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुज इन्द्रध्वजोपमौ ऐरावत विशानाग्रैः आपीडनकृतौ व्रणौ वज्रोलिखितपीनांसौ विष्णुचक्रपरीक्षतौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनकाङ्गुष्टौ स्वङ्गुलीतललक्षितौ संहतौ परिगारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ शतजगल्पेन सुषुषितेन सुगन्धिना चन्दनेन पराद्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्व देवदानवराविनौ ददर्श स कपिस्तस्य बाहूशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहि ऋषिताविव ताभ्यां स परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे अचलसङ्काशः शृङ्गाभ्यामिव मन्दरः चूदपुन्नागसुरभिः वकुलोत्तमसंयुतः मिष्टान्नरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयनानस्य विनिश्वासः पूरयन्निव तद्गृहं मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननं रक्तचन्दनदिग्धेन तथाहारेण शोभिना पीनायतविशालेन वक्षसाभिविराजितं पाण्डरेणापविद्धेन
क्षौमेन क्षतजेक्षणं महार्हेण सुसंवीतं पीतेनोत्तमवाससा माषराशिप्रतीकाशं निःश्वसन्तं भुजङ्गवते गाङ्गे महतितो यान्ते प्रसुप्तम् इव कुञ्जरं चतुर्भिः काञ्चनैर्दीपैः दीप्यमानचतुर्दिशं प्रकाशीकृतसर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलकदाश्चान्या ददर्श सुमहात्मनः पत्नी स प्रियभार्यस्य तस्य रक्षपतेर्गृहे शशिप्रकाशवदनाः चारुकुण्डलभूषिताः अम्लानमाल्याभरणा ददर्श हरियूतपः नृत्तवादित्रकुशलाः राक्षसेन्द्रभुजाङ्गाः वराभरणधारिण्यो निषण्णा ददृशे हरिः वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषितां ददर्श तापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानं तद् नभस्तारागणैरिव मदव्यायामकिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तदैवान्या कोमलै नृत्तशालिनी विन्यस्तशुभशर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनीपोतमाश्रिता अन्या कक्षगतेनैव मट्टुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पडगं चारु सर्वाङ्गी पीड्यशेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी काचित् वंशं परिष्वज्य सुप्ता कमललोचना रहप्रियतमं गृह्य सखामेव हि कामिनी विपञ्चीं परिगृह्यान्या नियता नृत्यशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशैः मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वान्तरस्तेन कक्षगेन कृशोदरी पणवेन सह निन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यन्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणं वत्सम् उपगूह्येव भामिनी काचिदाडम्बरं नारी बुधसंयोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीम् अभविद्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगूह्या बला सुप्ता निद्रा बलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दु सदृशानना अन्यामालिङ्ग्य सुश्रोणीं प्रसुप्ता मदविह्वला आदोद्यानि विचित्राणि परिष्वज्या परास्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव तासामेकान्तविन्यस्ते शयानां शयने शुभे ददर्श रूपसम्पन्नाम् अपरां स कपिस्त्रियं मुक्तामणिसमायुक्तैः भूषणैः सुविभूषितां विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमं गौरीं कनकवर्णाङ्कीम् इष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुः भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तः
ननन्द हरियूतपः आस्फोटयामास चुचुम्बपुच्छं ननन्द चिक्रीड जगौ जगाम तम्बान् अरोहन् निपपाद भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे दशमः सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।